ஸ்ரீ குருப்போ நம. வந்தே வேதாந்த தேசிகம். ஸ்ரீ பூஸ்துதோ விம்சதி தமஹ ஸ்லோக. அஸ்மின் ஸ்லோகே பூதேவ்யாஹ அபிஷேசனம் விஷய. அபிஷேசன க்ரியாயாம் கலஷஹ ஜலம் ஆம்ரபத்ராணி அபிச கலஷஹ ரஜ்ஜுனா ஓதப்ரேததயா பத்தோ பவதி தேஷாமேவ வஸ்தூனாம் வர்ணனம் स्वस्यैव विलक्षणशैल्या करोति कविः. श्लोकावगमनानन्तरम् अस्माकं पुरतः सुमनोहरं रम्यं किञ्चित् चित्रं सन्दृश्यते. कवितार्किकसिंहस्य कल्पनाशक्तिः अस्मान् विस्माययति इत्यत्र नास्ति संशयः. केयं कल्पना, किमिदं सुमनोहरं चित्रं यदस्माकं मक्षिसाद् भवति इति पश्यामः वयम् आदौ श्लोकानुसन्धानम्. आसक्तवासवशरासनपल्लवैस्त्वां संवृद्धये शुभतटिद्गुणजालरम्यैः देवेश दिव्यमहिषीं धृतसिन्धुतोयैः जीमूतरत्नकलशैरभिषिञ्चति द्यौः. पदविभागः द्यौः देवेश दिव्यमहिषीं त्वाम् आसक्तवासवशरासनपल्लवैः शुभतटिद्गुणजालरम्यैः धृतसिन्धुतोयैः जीमूतरत्नकलशैः संवृद्धये अभिषिञ्चति. द्यौः अर्थात् आकाशः, व्योमस्थलम्. अस्यापि शब्दस्य स्वारस्यं यत् आकाशः, अन्तरिक्षः, दिव, अभ्र, व्योमन्, अम्बर, नभस, गगन, ख, विहायस, नाक, अव्यय, तारापथ, कीलाल, रोधस इत्यादि विविध पदेषु सत्सु अपि द्यौः इति स्त्रीलिङ्गशब्दः प्रयुक्तः. श्लोके अभिषिञ्चिता भवति पृथिवी, तत्कर्मणि कर्ता अस्ति आकाशः. तस्यैव द्यौः इति स्त्रीलिङ्गपदेन अत्र व्यवहारः दृश्यते. या अभिषिञ्चति सा सुवासिनी स्त्री इति ध्वनिः अत्र. अग्रे देवेश दिव्यमहिषीं, देवेशः देवनाथः देवादिदेवः श्रीमन्नारायणः, तस्य दिव्यमहिषीं तस्य पत्नीं त्वां भवतीम् आसक्तवासवसर शरासनपल्लवैः. आसक्ताः संलग्नाः, समन्तात् सक्ताः इति. वासवः नाम इन्द्रः. तस्य वासवशरासनं नाम शरासनं धनुः. वासवशरासनं नाम इन्द्रधनुः इत्यर्थः. पल्लवः अर्थात् मङ्गलार्थं बद्धाः आम्रकेसलयानि. तेषु तैः आम्रदलसङ्घात अथवा अलङ्कृतैः इत्यर्थः. शुभतटिद्गुणजालरम्यैः, शुभतटिदेव गुणजालं तन्तुसङ्घातः. तैः गुणः नाम तन्तुः. तस्य जालं कलशस्य परितः ओतप्रोततया अभिषेचनावसरे तन्तुबन्धः भवति. कलशः तन्तुसङ्घातसंवीतः. तटित् आकाशे सन्दृश्यमानः तटित् सौदामिनी, सा एव तन्तुरूपेण कलशं परितः बद्धा अस्ति इति ऊह्यमत्र. स कलशः कः? अत्र जीमूतः इति अग्रे वर्ण्यते. मेघः एवमुह्यतां. मेघः एव कलशः. तत्र जायमाना सौदामिनी एव ओतप्रोततया कलशं परितः बद्धः तन्तुः. तत् कण्ठभागे अर्थात् कलशस्य गलभागे संलग्नाः
आम्रपत्राणि यानि च इन्द्रधनुरेव तत्र आम्रपत्ररूपेण अस्ति इति दृश्यमत्र. अहो कियद् रमणीयमिदं कलशस्य दृश्यम्. अग्रे धृतसिन्धुतोयैः समुद्रजलं धरन्ति कलशाः. के इमे कलशाः? जीमूतरत्नकलशैः. जीमूताः मेघाः, ते एव रत्नकलशाः. न सामान्याः कलशाः, रत्नैः खचिताः कलशाः. संवृद्धये सस्यादीनां संवर्धनाय त्वां भवतीम् अभिषिञ्चति, अभिषेचनक्रियां करोति इति. कलशैः शिरसि मन्त्रजलपातनम् अभिषेचनम् इत्युच्यते. आहत्यत्र द्यौः अर्थात् काचित् सुवासिनी, द्यौः आकाशः. द्यौः इति स्त्रीलिङ्गपदस्य प्रयोगस्य विशेषः पूर्वमुक्तः. अस्यैव द्यौः इति पदस्य प्रयोगबलेनैव प्रायः भूदेवीम् अभिषिञ्चमाना काचित् सुवासिनी स्त्री इति कवेः विवक्षा. अत्र कर्त्री द्यौः. सा जलपातनेन भूदेवीम् आर्द्रीकरोति. यथा मेघाः आकाशात् जलं पातयन्ति तदा भूः पुलकिता सति अभिषिक्ता भवति. अर्थात् मेघजलसंस्पर्शनेन भूदेव्याः परिपोषणेन सस्यं प्ररोहति. तद्वदिदानीमेव मेघाः वर्षन्ति इति अवगम्यते. तत्र मेघाः यदा वर्षन्ति तदानीमेव वयं मनुष्याः समृद्धाः भवेम. एनां प्रक्रियां वेदान्तदेशिकाचार्याः सुमनोहरशैल्या कविनयेन उपवर्णयति यत् मेघो नाम कलशेन द्यौः भूदेवीम् अभिषिञ्चति. अत्र मेघ एव रत्नकलशः. स च कलशः इन्द्रधनुः तत्र कलशस्य कण्ठभागे बद्धाः आम्रकिसलयं वृष्टिसमये सन्दृश्यन्ते याः सौदामिनीः तटित् ताः एव कलशं परितः बद्धाः तन्तवः. कलशेऽस्मिन् समुद्रजलं पूरितमस्ति. एवं विधेन कलशेन देवेशस्य, देवाधिदेवस्य, श्रीमन्नारायणस्य दिव्यमहिषीं, पट्टमहिषीम् अभिषिञ्चति सुवासिनी द्यौः इति भावः. यथा पूर्वमुक्तम् एतादृशदृश्यमेव तस्य कल्पना एव अत्यन्तरमणीया, मनोहरी भवति इति किमुत वक्तव्यम्. यदि कश्चन चित्रकारः एनां कल्पनां ज्ञास्यति तर्हि कियत् सुन्दरं चित्रं रचयितुं शक्नोति. तादृशं रम्यं चित्तहारिचित्रम् अस्मान् अवश्यं रञ्जयति. अहो कवेः अस्य कवनशक्तेः पराकाष्ठा. अस्मान् अवश्यमत्र विस्मायेति इत्यत्र नास्ति संशयः. अग्रिमः श्लोकः अग्रिमे भागे चर्च्यते. निगमान्तमहादेशिकाय नमः. आसक्तवासवशरासनपल्लवैस्त्वां संवृद्धये शुभतटिद्गुणजालरम्यैः देवेश दिव्यमहिषीं धृतसिन्धुतोयैः जीमूतरत्नकलशैरभिषिञ्चति द्यौः.